ఓం శ్రీమాత్రే నమః. భూమౌస్ఖలితపాదానాం భూమిరేవావలంబనం త్వయి జాతాపరాధానం త్వమేవ శరణం శివే. శివశక్త్యాయుక్తో యది భవతి శక్తః ప్రభవితుం న చేదేవం దేవో న ఖలు కుశలస్పందితమపి అత స్వామారాధ్యాం హరిహర విరించాదిభిరపి ప్రణంతుం స్తోతుం వా కథమకృత పుణ్యః ప్రభవతి. తనీయాంసుం పాంసుం తవ చరణ పంకేరుహభవం విరించి సంచిన్వన్ విరచయతి లోకాన వికలం వహత్యేనం సౌరిః కథమపి సహస్రేణ శిరసాం హర సంక్షోధ్యయనం భజతి బసితో ధూళన విధిం. అవిద్యానామంతస్తిమిరమిహిరద్వీపనగరీ జడానాం చైతన్యస్తబకమకరందశ్రుతిజరీ దరిద్రాణాం చింతామణిగుణనికా జన్మజలదో నిమగ్నానాం ద్రంష్ట్రా మురరిపువరాహస్య భవతి. త్వదన్యః పాణిభ్యామభయవరదో దైవతగణः త్వమేకా నైవాసి ప్రకటితవరాభీతివినయా మయా త్రాతుం దాతుం ఫలమపి చ వంచాసమధికం శరణ్యే లోకానాం తవ హి చరణామేవ నిపుణో. హరి స్వామారాధ్యాం ప్రణతజన సౌభాగ్యజననీం పురా నారీ భూత్వా పురరిపుమపి క్షోభమనయత్ స్మరోపి త్వాం నత్వా రతినయనలేహేన వపుషా మునీనామప్యంత ప్రభవతి మోహాయ మహదాం. ధనః పాష్పమౌర్వీ మధుకరమయీ పంచవిశిఖాః వసంతః సామంతో మలయమరుదాయోదనరదా తదాప్యేకः సర్వం హిమగిరిసుతే కామపి కృపా అపాంగత్వే లబ్ధా జగదిదమనంగో విజయతే. గుణత్వాంచీదామా కరికలభ కుంభస్తననత పరిక్షీణా మధ్యే పరిణత శరశ్చంద్రవదనా ధనుర్బాణాం స్వాసం శృణిమపి దదానా కరతలై పురస్తాదాస్థానః పురమతితురాహో పురుషికా. సుధా సింధోర్मध्ये సురవిడపి వాటీ పరివృతే మణిద్వీపే నీపో పవనవతి చింతామణిగృహే శివాకారే మంచే పరమశివ పర్యంక నిలయాం భజంతి త్వాం ధన్యా కతిచన చిదానందలహరీం. మహీమూలాధారే కమపి మణిపూరే హుతవహం సితం స్వాదిష్టానే హృది మరుతమాకాశముపరి మనోపిభ్రూ మధ్యే సకలమపి భిత్వా కులపదం సహస్రారే పద్మే సహరహసి పత్యా విహరసే. సుధాధారాసారే చరళయుగళాంతిర్విగళతైః ప్రపంచం సించంతి పునరపి రసాంనాయమాసా అవాప్య స్వాభూమిం భుజగనిభమధ్యష్టవలయం స్వమాత్మానం కృత్వా స్వపిశకులకుండే కుహరిణి. చతుర్భిः శ్రీకంఠైः శివయువతిభిः పంచభిరపి ప్రభిన్నాభిः శంభో నవభిరపి మూలప్రకృతిభిः చతుస్సత్వారింశద్వసదలకళాసత్రిబలయా త్రిరేకాభిः స్వార్ధం తవ శరణకోణాः పరిణతాः. త్వదీయం సౌందర్యం తుహినగిరికన్యే తులయితుం కవీంద్రాः కల్పంతే కథమపి విరించి ప్రభృతయः యదా లోకా సౌఖ్యాదమరళనాయాంతి మనసా తపోభిర్దుష్పాపం అపి గిరిశ సాయుజ్య పదవీ. నరం వర్షీయాంసం నయన విరసం నర్మసు జడం తవాపాంగాలోకే పతితమనుధావంతి సతసః గలద్వేణీ బంధాः కుచకలస విస్రస్తశిచియాः హఠాత్ కట్యత్యాంజో విగళిత దుకూలా యువతయः. క్షితौ షట్పంచాశద్విషమధిక పంచాశదదుకే ఉదాసే ద్వాషష్టి చతురధిక పంచాశదనిలే దివి త్రిష్టిం సన్మనసి చతుషష్టిరితి మయూకాస్తేషామప్యపరితవ పాదాంబుజయుగం. శరజ్యోత్స్నాం శుద్ధాం సచీత జటాజూటమకుటాం వరత్రా సత్రాణా స్ఫటిక గుటికా పుస్తకకరాం సగృహ్ణత్వా నత్వా కథమివ సతాం సన్నిదదతే. मधुक्षीरा द्राक्षा मधुरि मधुरीणाः फणितयः। कवीन्द्राणां चेतः गमनबलबालापत्तपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं। विरिञ्च प्रेयस्या तरुणतरशृङ्गारलहरी गभीराभिर्वाभिर्विदधति सदां रञ्जनममि। सवित्री वीर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्याद्याभिस्त्वां सहजरणि सञ्चिन्तयति यः। सकर्ता काव्यानां भवति महता भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः। तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामूर्वी मरणिमणिमग्ना स्मरति यः। भवन्त्रस्य तस्याध्वनहरिणशालीन नयनाः सहोर्वस्यावस्या कति कति न गीर्वाणगणिकाः। मुखं बिन्दुं कृत्वा कुचयुगमदस्य तददो हरारार्धं ध्यायेद्यो हरमहिषिते मन्मदकलां। स सद्यः संक्षोभं नयति वनिता इत्यदि लघु त्रिलोकीमप्यासु भ्रमयति रवीन्द्रस्तनयुगाम्। किरन्तीमङ्ग्यभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः। ससर्पाणां दर्पं शमयति शकुन्दाधिप इव ज्वरपृष्ठान् दृष्ट्या सुखयति सुधाधारशिरया। तटिल्लेखा तन्वीं तपन शशि वैश्वानरमयीं निषण्णां षण्णामप्यपरिकमलानां तव कलां। महापद्माटव्यां हृदितलमलमायेन मनसा महन्तः पश्यन्तो ददिति परिमाह्लादलहरीं। भवानि त्वं दासे मयि वितर दृष्टिं सकरुणां इतिं स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः। तदैव त्वं तस्मै दिशि सायुज्यपदीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। त्वया हृत्वं वामं वपरिपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमपि शङ्के हृतमभूत्। यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटाम्। जगत्सूते दाता हरिरवति रुद्रक्षपयति तिरस्कुर्वन्नेतत्स्वमपि वपुरीस्थिरयति। सदा पूर्वः सर्वं तथितमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोः भूलतिकयोः। त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता। तदा हित्पद्वादोद्वहनमणिपीठस्य निकटे सीता हेते सस्वन्मुकुलितकरोत्तं समकुटाः। विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनासो भजति वनदन्दो याति निधनं। वितन्द्री माहेन्द्री विततरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति सत्पतिरसौ। जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गतिः प्रादिक्षण्या क्रमणमसनाद्याहुतिविधिः। प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्या पर्याया स्तव भवतु यन्मे विलसिताम्। सुधामप्यास्वाद्या प्रतिमय जरा मृत्युहरिणीं विपद्यन्ते विश्वे नितिशतमकाद्यादिविशदा। कराळं यच्छेलं कबलितवतः कालकलना न शम्भुस्तन्मूलं तव चरणिताटङ्कमहिमा। किरीटं वैरञ्चं परिहर पुरः कैटवभिदः कठोरे कोटीरे स्खलसि जहि जम्बारि मकुटं। प्रणम्रेष्वेतेषु प्रसमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते। स्वदेहोद्भूताभिगृणिभिरणिमध्याभिरभितः निषेव्ये नित्ये त्वा महमिति सदा भावयति यः। किमाश्चर्यं तस्य तृणे समृद्धं तृणयतो महासंवर्ताग्निं विरचयति नीराजनविधिम्। चतुष्षष्ट्यातन्त्ये सकलमतिसन्धाय भुवनं। सितः सत्तः सिद्धि प्रसव परतन्त्रैः पशुपतिः। पुनस्तन्निर्बन्धादखिल पुरुषार्धैकघटना स्वतन्त्रं ते తంత్రం క్షితితలమవాతీత రదిదం. శివశక్తిः కామాక్షితిరతరవిసీతకిరణः స్మరోహంసస్తస్తా సదనచరపారామారహర్యः అమే హృల్లేఖాభిసృస్భిరవసానేషు ఘటితాः భజంతే వర్ణాస్తే తవ జనని నామావయవతాం. స్మరం యోనిం లక్ష్మీం తృతీయమిదమాదౌ తవ మనో నిదాయేకే నిత్యే నిరవధి మహాభోగరసికా భజంతే త్వాం చింతామణిగుణనిబద్ధాక్షవలయాः శివాగ్నో జుహ్వాంత సురభిగతుడారాహృతి సతైः. త్వం శంభో శశిమిహిరవక్షోరుహయుగం తవాత్మానం మన్యే భగవతి నవాత్మానమనగం అతః శేషः శేషీ తయముభయ సాధారణతయా సితः సంబంధో వాం సమరసపరానందపరయోः. మనస్త్వం వ్యోమత్వం మరుదసి మరుత్సాతిరతిరసి త్వమాపస్త్వం భూమి స్వయి పరణతాయాం నహి పరం త్వమేవ స్వాత్మానం పరిణమయితం విశ్వవపుషా చిదానందాకారం శివయువతి భావేన బిభృషే. తవాజ్ఞాచక్రస్థం తపన శశికోటిద్యుతిధరం పరం శంభుం వందే పరమిళిత పార్శ్వం పరిచిత యమారాధ్యాన్ భక్తా రవి శశీనామ విషయే నిరాలోకే లోకే నివసతి బాలోక భువనే. విశుద్ధౌ తే శుద్ధ స్ఫటిక విశదం వ్యోమజనకం శివం సేవే దేవీమపి శివ సమానం వ్యవసితాం యయోః కాంత్యాయాంత్యా శశికిరణ సారూప్య సరణి విద్యూతాంతర్భాంతా విలసిత చకోరీవ జగతి. సమన్మేలత్సంవిత్కమలమకరందైకరసికం భజేహం సద్వందం కిమపి మహతాం మానసచరం యదాలాపాదష్టాదశగుణిత విద్యాపరిణతిः యదా దత్తే దోషా గుణమఖిలమభ్యుపయవ. తవ స్వాదిష్టానే హృతవమధిష్టాయ నిరతం తమీడే సంవర్తం జనని మహతీం తాంచ సమయాం యదా లోకే లోకాన్ దహతి మహతి క్రోధకలితే దయార్ధాయా దృష్టి శిశిరముపచారం రచయతి. తటిత్వంతం శక్త్యాతిమర పరిపందిస్ఫురణయా స్ఫురన్నానారత్నాభరణ పరిణతేంద్రధనుషం తవ శ్యామం మేఘం కమపి మణిపూరైక శరణం నిషేవే వర్షం తం హరమిహిర తప్తం త్రిభువనం. తవాధారే మూలే సహ సమయాలాస్య పరయా నవాత్మానం మన్యే నవరస మహాతాండవనటం ఉభాభ్యామేతాభ్యాముదయ విధిముద్యస్య దయ్యా సనాదాభ్యాం యజ్ఞే జనక జననీ మజ్జగదిదం. గతైర్వాణిక్యత్వం గగనమణిభిస్కాంద్రఘటితం కిరీటం తే హైమం హిమగిరిసితే కీర్తియతియः సనీడే యచ్ఛాయాశ్చరణసబలం చంద్రసకలం ధనుఃసౌనాసీరం కిమతి నినిబధ్నాతి ధిష్ణాం ధునోతుధ్వాంతం నస్తులిత తలితేందీవరవనం ఘనశ్లగ్ధం శ్రక్ష్ణం చక్రనికరంబం తవ శివే యదీయం సౌరభ్యం సహజముపలబ్ధం సుమనసో వసంతస్మిన్ మన్యే బలవదన వాటీ విటపినాం. తనోతు క్షేమం నస్తవ వదన సౌందర్యలహరి పరీవాహస్తోతా సరణిరివ సీమంత సరణిః వహంతి సింధూరం ప్రబల కబరీ భారతిమిరా ద్విషా బృందైర్బందీ కృతమివ నవీనార్క కిరణం. అరాళై స్వాభావ్యాదలికలభ విరళకైः పరీతం తే వక్తం పరిహస్తి పంకేరుహరుచిం ధరస్మేరే యస్మన్ దశరథ కింకల్కరుచిరే సుగంధౌ మాద్యంతి స్మరదహన చక్షుర్మధులిహ లలాటం లావణ్యం ద్యుతివిబలమాభాతి తవ యత్ ద్వితీయం తన్మన్యే మకటఘటితం చంద్రసకలం విపర్యాసన్యాసాదుభయమపి సంభూయ చవితः సుధాలేపస్యూతిः పరిణమితిరాకాహిమకరः. భ్రోభుగ్నే కించిత్ భువన భయభంగవ్యసరిణి త్వదీయే నేత్రాభ్యాం మధుకరుచిభ్యాం ధృతగణం ధనుర్మన్యే సవ్యే తరకరగృహీతం రతిపతేः ప్రకోష్ఠే ముష్టో చ సదేతి నిగూఢాంతరముమే. हः सूते सभ्यं तव नयनमर्कात्मकतया त्रिया मां वामन्ते सृजितरजनीनायकतया तृतीया ते दृष्टिदलदलिति हेमाम्बुजरुचि समादत्ते सन्ध्यां दिवसनिशयोरन्तर्सरीम्। विशाला कल्याणी स्मृतिरयोध्या कुवलयै कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्ट्यस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते। कवीनां सन्दर्भस्तबकमकरन्दैकरसिकं कटाक्षव्याक्षेपा भ्रमकल्पोकर्णयुगलम् अमुञ्चन्तौ दृष्ट्या तव नवरसास्वादतरलौ असूया संसर्गादलिकनयनं किञ्चिदरुणम्। शिवे शृङ्गारार्द्रा तरिधरणे कुत्सनपरा सरोषा गङ्गायां गिरिसनयने विस्मयवती हराहिभ्यो वीता सरसरुह सौभाग्यजनी सखीषु स्मेराते मयि जनि दृष्टिः सकरुणाम्। गते कर्णाभ्यन्नं गरुडिव पक्ष्माणि ददति पराम्बेतश्चित्रा प्रसमरसविद्रावणफले इमे नेत्रे गोत्रा दलपतिकुलोचं सकलिके तवा कर्णाकृष्टा स्वरसरविलासं कलयतः। विभक्त्यैवर्णं व्यधिकरति लीलाञ्जनतया विभाति त्वन्नेत्र तृतीयमिदमेषा न दीयते। पुनःस्रष्टुं देवान् द्रोणहरिरुद्रानुपर्तान् रजसत्त्वं बिभ्रत्तम इति गुणानां त्रयमिव। पवित्रीकर्तूनः पशुपतिपराधीनहृदये दयामित्यन्येति तरुणधवलसामरुचिभिः न तस्सोणो गङ्गा तपनतनयेति ध्रुवमयं त्रयाणां तीर्थानामुपणे संवेदमनघम्। निमेषन्मेषाभ्यां प्रलयमदयं याति जगति तवेत्याहं सन्तो धरणिधरराजन्यतनये त्वदन्मेषाज्ञातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषस्तव दृशः। तवापन्ने कर्णे जपनेन पैशून्यचकिताः निलीयन्ते तोये नीतमनिमेषाः सपरिकाः यञ्च श्रीर्बद्धा शतपुटकवाटं कुवलयं जहाति प्रत्यूषे निशविकटय्य प्रवसति। दृशादाग्री अस्यादरदलनिरोत्पलरुचा तनीयांसं दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भगवति न स्नेहानिरेता वने वा हर्म्ये वा समकरनिपातो हिमकरः। अराळन्ते वाळीयुगलमगराजन्यतनये न केषामादत्ते कुसुमसरकोदण्डकुदुकं तिरश्चीनो यन्त्राश्रवणपदमुल्यङ्गविलसन् अभाङ्गव्यासाङ्गो दिशसरसन्धानधिष्णाम् स्फुरद्गण्डा भोगा प्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मदरथं यमारुह्यादृह्या तव नदमर्केन्दुशरणं महावीरो मानः प्रमदपतये सज्जितवते। सरस्वत्या सूक्ति अमृतलहरी कौसलहरिः पिबन्त्या सर्वाणि श्रवणशुल्काभ्याम् अविरलं चमत्कारा श्लाघा चरितसरसः कुण्डलगणो जलत्कारैस्तारैः प्रतिवचनमाचस्त इव ते। असौ नासा वंशास्तु हिरगिरिवंशध्वजपटे त्वदीयं नेदीयः फलतफलमस्माकमुचितं वहात्यन्तर्मुक्ता शिशिरकरनिःश्वासगलिताः समृद्धायास्तासं बहिर्मसुक्ता मुनिधरः। प्रकृत्या रक्ताया सवचन्दत्तदरुचे प्रवक्षे सादृश्यं जनयति फलं विद्रुमलता न बिम्बं तद्बिम्बं प्रतिफलनरागातरणितं तुलामध्यारोढं कथमिव न लज्जेत कलया। स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासी अतिरसतया चञ्चुजडिमा अतस्ते सीतांसो अमृतलहरी माम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्जिकधिया। अविश्रान्तं प्रद्युर्गुणगणकदाम्रेण जपा जपा पुष्पच्छाया तव जननि जिह्वाति यैत्सा यदग्रासीनायाः स्फुटिदृशदच्च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। रणे जित्वा दैत्यान् अपहृत्य सरस्यैकवचिभिः निवृत्ते चड्डां सा त्रिपरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रे शशिविसदनकर्पूरसकला विलीयन्ते मातस्तव वदनताम्बूलकवला। विभञ्जा गायन्ति विविधमपदानं पशुपते। स्वयारब्धे वक्तं चलति सरसा साधुवचने। त्वदीयैर्माधुर्यैरपलपति तन्त्री कलरवां निजां वीणां वाणी निचुलिचोळेन निभृतम्। कराग्रेण स्पष्टं तुहिणगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरुदरपानाकुलतया। करग्राह्यं शम्भो मुकुरकुरवृन्तं गिरिसुते कथं कारं ब्रूमस्तव सुभकमौपम्यरहितम्। भुजाश्लेषा नित्यं पुरदमैतिः कण्टकवती तव ग्रीवा दत्ते मुखकमलनाळश्रियमियं। स्वतस्वेताकारा गुरुबहळजम्बालमलिना मृणालीलालित्यं वहति यदोहारलतिका। गणैरेकस्त्रिस्सो गतिगमकगीतैकनिपुणे विवाहभ्यानद्या प्रगुणगुणसङ्ख्या प्रतिभुवा विराजन्ते नानाविधिमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमा नैव ते। मृणाली मृद्वीनां तव भुजलतानां चतस्पृणां चतुर्भः सौन्दर्यं सरसिजिभवसौतिवदनैः नखेभ्यः सत्रस्यन् प्रदन्मदनादन्दिकरिपो चतुर्णां शेषाणां समभयहस्तार्पणधिया। नखानामुद्यते नवनलरागाहं विहस्तां कराळं ते कान्तिं कथयामः कथमुमे। कयाचिद्वा साम्यं भजतु कलया हस्तकमलं यदि क्रीडा लक्ष्मी चरणतरलाक्षारसचनम्। समं देवी स्कन्दादिपवदनपीतं स्तनयुगं तवेदं नः खेदं हरतु सत्तं प्रश्नतमुखं। यदा लोक्या शङ्काकुलितहृदयोहासजनका स्वकुम्भौ हेरम्बः परिमुष्टि हस्तेन जडति। अमोते वक्षोजामृतरसमाणिक्यकुतपौ न सन्देहस्पन्दो नगपति पताके मनसि नः। पिबन्तौ तौ अस्मा अभिदतवधूसङ्गरसिकौ कुमारावद्यापि द्विरदवदना कौञ्चदलनौ। महत्यम्बः सम्भेरमदनजकुम्भप्रकृतिभिः क्षमारब्धां मुक्तामणिभिरमलां हारलतिकां कुजाभोगा बिम्बा अरदति रुचिभिरन्तः सबलितां प्रदापव्यामिश्रां पुरदमितिः कीर्तिमिवते। तव स्तन्यं मन्ये धरणधरकन्ये हृदयतः वयः पारावारः परवस्ति सारस्वतमिव दयावत्यादित्यं द्रवणशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता। हरक्रोधा ज्वालावळिभिरवलीडेन वपुषा गभीरे तेनापि सरसि कृतसङ्गो मनसिदा समन्तस्थो तस्मा अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति। यदि तत्कालेन्द्री तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चित् तव जननि यद्भाति सुधियां इमद्यन्योन्यं कुचकलशयोरन्तर्गतं तनूभूतं व्योम प्रविशदिव नाभिकुहरिणीम्। शिरो गङ्गा वर्तास्तनमुकुलरोमावळिलता कलावालं कुण्डं कुसुमसरतेजोहुतभुजः रते लीलागारं किमपि तव ताभिगिरिसुते बिलद्वारं सिद्धे गिरिसि नयनानां विजयते। निसर्गः क्षीणस्य तनतटबिरेण क्लमजुषो नमन्मूर्ते नारी तिलकसनकैस्तुट्यदेव चिरन्ते मध्यस्य तृट्नि तीरतरुणा समावस्थस्तेम्नो भवतु कसलं शैलतनये। कुचौ सद्यः सिद्ध्या तटघटितशूर्पासभिदुरौ कषन्तो दोर्मूले कनककलसावो कलयता तव त्रातुं बङ्गालमिति वलग्नं तनुभुवा त्रिदानग्नं देवी त्रिविल्लवलीवल्लिबिरवा। गुरुत्वं विस्तारं क्षितिधरवतिः पार्वति निजात् नितम्बः दाचिद्या त्वयि हरणरूपेण निदधे। अतस्ते विस्तीर्णो गुरुरेमदेशं वसुमती नितम्बः प्राग्भार सदयति लघुत्वं नयति च। करीन्द्राणां सुन्नान् कनककदलीकाण्डपटलीम् उभाभ्यामोरुभ्यामुपि निर्जित्य भवति सुवृत्याभ्यां प्रत्यः प्रणतिघटनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विविधकरिकुम्भद्वयमपि। पराजेतुर्नुद्रं त्रिगुणसरगर्भौ गिरिसुते निषङ्गे जङ्गे ते विषमविशिको बाणमकृता यदाग्रे दृश्यन्ते दशसरफलाः पादयुगळे। నకాగ్ర స్వద్మాన స్వరమకట సానేక నిశిత. స్మృతీనామూర్ధానో దదతి రవయో శేఖరతయా మమాప్యేతౌ మాతా సరసి దేయా దేహి చరణౌ. యయోః పాద్యః పాత పశుపతి జటాజూటతటిని యయోర్లక్షా లక్ష్మీ అరుణ హరి చూడామణి రుచిః. నమో వాకం బ్రూమో నయన రమణీయాయ పదయో తవాస్మై ద్వందాయ స్ఫుటిరుచిరసాలక్త కవతే. అసూయాత్యత్యంతం యదభిహననాయ స్పృహయతే పశూనామీశానః ప్రమదవన కంకేళి తరవే. వృషా కృత్వా గోత్రస్థలనమత వైలక్షణమితం లలాటే భట్టారం చరణకమలే తాడయతి తే. చిరాదంతశల్యం దహనకృతి మున్మూలితవతా తులాకోటిక్వాణే కిలికిలితమీశాన రిపుణా. హిమానీ హంతవ్యం హిమగిరి నివాసైక చతురౌ నిశాయాం నిద్రాణాం నిశ్చరమ భాగే చ విశదౌ. వరం లక్ష్మీం పాత్రం శ్రీమతి సుదంతో సమేనాం సరోజం తత్పాదో జనని జయతిశ్చిత్రమేకం. పదంతే కీర్తీనాం ప్రపదముపదం దేవి వపదాం కథం నేత సద్భిः కట్న కపటే కర్పరతులాం కథం నాపాణిభ్యాముపయమన కాలే కురవిదా యదా దాయాన్యస్తం దుషిదైమానేన మనసా. నకైర్నాకా స్త్రీణాం కరకమల సంకోశసుభిः తరుణాం దివ్యానాం అస్తివతే చండిచరణౌ ఫలాని స్వస్తేభ్యः కిసలే కరాగ్రేణ దదతాం దరిద్రేభ్యో భద్రాం శ్రీమనిసు మాహ్నాయ దదతో. దదానే దీనేభ్యः శ్రీమనిసమాసానుసదృశీ మమందం సౌందర్యం ప్రకరమకరందం వికరతి తవాస్మిన్ మందారస్తవక సుభకే యాతి చరణే నిమజ్జన్నజ్జీవ కరణశరణే సచ్చరణతాం. పదన్యాస క్రీడా పరిసేమివారబ్ధ మనసः స్ఖలంతస్తే కేలం భవన కలహంసాన జహతి అతశేషాం శిక్షాం శుభకమణి మంజీర రణిత చలాదాచక్షాణాం చరణకమలం చారు చరితే. కదాస్తే మంచత్వం ద్రుహిణ హరిరుద్రేశ్వర భృతः శివస్వచ్ఛాయా కపటఘటిత ప్రచ్ఛదపడः త్వదీయానాం భాసాం ప్రతిఫలన రాగారుణతయా శరీరీ శృంగారో రస ఇవ రోసాం దౌగ్ధి కుతుకం. అరాళాకేశేషు ప్రకృతి సరళా మందహసితే శిరీషాభా చిత్తే దుషదుపలకోభా శోభాకుచతటే కృశం తన్వీ మధ్యే పృథురసజారోహ విషీ జగత్రాతం సంభోర్జయతి కరుణా కాంచిదరుణా. కళంక కస్తూరి రజనికర బింబం జలమయం కళంక కస్తూరి రజనికర బింబం జలమయం కళాభిः కర్పూరై మరకత కరండం నిబిడితం అతస్వద్భోగేన ప్రతిదినమిదం రిక్తకుహరం విధిర్భూయో భూయో నిబిడయతి నూనం తవ కృతే. పురారాతేరంతఃపురమసి తతస్వచ్చరణయో సపర్యా మర్యాదా తరళకర్ణామసలభా తదా హేతి నీతా సతమకముఖా సిద్ధిమతులాం తవద్భారోపాంతో స్థుతిభిరణి మధ్యాభిరమరా. కళత్రం వైదాత్రం గతి గతి భజంతేన కవయः శ్రియో దేవ్యా కో వా న భవతి పతిः కైరపి ధనైः మహాదేవం హిత్వా తవ సతి సతీ నామ చరమే కుచాభ్యామాసంగ కురవకతరోరప్య సులభः. గిరామాహుర్దేవేంద్రుహణ గృహీమాగమ విదు హరేహ పత్నీం పద్మాం హరసచరీ ముద్రితనయాం తురీయా కాపిత్వం దురదిగమ నిస్సీమ మహిమా మహామాయా విశ్వం భ్రమయసి పరబ్రహ్మ మహిషీ. కదా కాలే మాతః కదయ కలిలక్తకరసం పిబేయం విద్యార్థి తపసరణ నిర్ణేజన జలం ప్రకృత్యా మూకానామపి చ కవితా కారణతయా కదా దత్తే వాణీ ముఖ కమల తాంబూల రసతాం. సరస్వత్యా లక్ష్మా విధి హరి సపంతో విహరతే రతేహ పాతివ్రత్యం శిథిలయతి రమ్యేణ వపుషా చిరంజీవన్నేవా క్షిపిత పశుపాసవ్యతికరः పరానందాభిక్యం రసయతి సతతత్వజనవాన్. ప్రదీపజ్వాలాభిర్దిశి దివసికర నీరాజన విధిः సుధాసూతే చంద్రోపల జలవైరక్య రచనా స్వకీయే రంభోభి సలినిధి సాహిత్యకరణం తదీయైర్భాభి స్తవ జనని వాచం స్తుతిరియం. స్మృతి స్మృతి పురాణామాలయం కరుణాలయం నమామి భగవత్పాదం శంకరం లోకశంకరం. ఇది శ్రీ శంకరాచార్య ప్రణీత సౌందర్యలహరి సమాప్తం. ఓం శ్రీమాత్రే నమః.